अब मैं आगे उपनिषद विषयक संस्कृत प्रवचन के लिए ब्रह्मचारी अभिनय जी को आमंत्रित करता हूँ। तो ब्रह्मचारी अभिनय जी मंच पर आएंगे और अपने प्रवचन को सबके समक्ष रखेंगे। ओम सर्वेभ्यो नमः। अस्मिन् सभागारे उपस्थिताः सम्माननीयाः मुनिमहाभागाः, विद्वांसाः, आचार्यगणाः, अतिथिमहानुभावाः, अभिभावकमहानुभावाः, मया सह पठने संलग्नाः सर्वे ब्रह्मचारी भ्रातृगणाः, सर्वेभ्यो मम हार्दिक अभिवादनं। नमो नमः। ओम। पूर्वं व्याकरणदृष्ट्या उपनिषद शब्दस्य अर्थः द्रक्ष्यामः। अन्यच्च नि इति उपसर्गपूर्वकात् विसरणगत्यवसादनार्थकात् उपनिषद शब्द सिद्ध्यते। अन्यच्च क्विप् प्रत्ययः भवति तस्मिन् चेत् अत्र उप इति उपसर्गस्य अर्थः समीपं वर्तते। अन्यच्च नीति उपसर्गस्य अर्थः निश्चयेन वर्तते चेत् अस्य अर्थः अभूत् उपनिषद्यते निश्चयेन प्राप्यते परब्रह्म अनया सा उपनिषद। यया मानव दुःखावसादो भवति सा उपनिषद। यया ब्रह्मज्ञानं ब्रह्मप्राप्तिश्च भवति सा उपनिषद। अतएव श्री शंकराचार्यः उपनिषद शब्दस्य अर्थः ब्रह्मविद्याद्योतकत्वेन स्वीकरोति। अन्यच्च सद्धातोः अर्थत्रयं वर्तते। अतः श्री शंकराचार्यः अर्थत्रयमाश्रित्य उपनिषद शब्दस्य अर्थः ब्रह्मविद्याद्योतकत्वेन स्वीयदृष्ट्या स्वीकरोति। उपनिषद यद्यपि उपनिषद इत्थं तु लोके उपनिषद शतद्वयपर्यन्तं मन्यन्ते, तथापि यद् तत्र मुख्यत्वेन मन्यन्ते तद् एकादशोपनिषदेव मन्यन्ते। तद्यथा ईश, केन, कठ, प्रश्न, मुण्डक, माण्डूक्य, श्वेताश्वतर, ऐतरेय, तैतरेय, छान्दोग्य, बृहदारण्यक इत्यादयः अर्थात् इति एकादशोपनिषदाः सन्ति। उपनिषदः सन्ति। एताः एव मुख्यत्वेन मन्यन्ते। अन्यच्च महर्षि दयानन्देनापि सत्यार्थप्रकाशे उक्तं यत् वेदांत दर्शनस्य अध्ययनात् पूर्वम् उपनिषद अवश्यमेव पठितव्या। अन्यच्च उपनिषदां महत्त्वं सर्वत्र विद्यते, न केवलं मुमुक्षुभिः अपितु सर्वसाधारणमनुष्यैरपि अस्याः महत्त्वम् उररीक्रियते। उपनिषदो हि भवाब्धिसन्तारिकाः तात्विकज्ञानप्रभासन्तानेन मानवान्तःकरणप्रदीपिका सुखशान्तिसाधिकाः वेदस्य देदीप्यमानरत्नभूताः सन्ति। ब्रह्मज्ञानस्य देदीप्यमानरत्नभूताः सन्ति। सर्वेष्वपि षड्दर्शनेषु उपनिषदां प्रभावः स्फुटमवलोक्यते। अन्यच्च यद् उपनिषदः सन्ति, प्रत्येका उपनिषद केनापि वेदेन सम्बद्धा वर्तते। यथा ईशोपनिषद यजुर्वेदेन सम्बद्धः अस्ति। अन्यच्च उपनिषत्सु वेदानां सारभागः प्रायशः अध्यात्मज्ञानस्य सकलोपि संग्रहः उपनिषत्सु समुपस्थाप्यते। उपनिषत्सु यत् विषयाः सन्ति संक्षेपतः वदामि। यत् किं ब्रह्म, क ईश्वरः, जीवात्मनः स्वरूपं किं, जीवात्मनः किं लक्ष्यं, जीवात्मनः जीवः ईश्वरात् भिन्नः अभिन्नः वा, सृष्टेः मूलरूपं किं, जगतः प्रादुर्भावः कथं भवति, जगतः प्रलयः कथं भवति इत्यादयः अनेकशो विषयाः उपनिषत्सु वर्तन्ते। अन्यच्च उपनिषदि ऋषिणा उक्तं यत् यदि अस्मिन् जीवने ब्रह्मसाक्षात्कारः नैव भवति तर्हि जीवनं निष्फलं।
ब्रह्मज्ञानेन जीवः मुक्तिं प्राप्नोति। अन्यच्च श्वेताश्वतरोपनिषदि अपि ऋषिणा उक्तं यत् तमेव विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते यनाय, अर्थात् तमेव परब्रह्म विदित्वा जीवः मुक्तिं प्राप्तुं शक्नोति, अन्यः द्वितीयः मार्गः न विद्यते। अन्यच्च तत्रैव वेदाभिमतः त्रैतवादोऽपि प्रस्तूयते। द्वासुपर्णा सयुजा सखायः समानं वृक्षं परिशस्वजाते, तयोरन्यः पिप्पलं स्वादुवत्ति अनश्ननन्यः अभिचाकसीति। अर्थात् अत्र एकः ईश्वरः अभोक्ता साक्षिरूपश्च, द्वितीयः जीवः कर्मफलभोक्ता, तृतीया प्रकृतिश्च अचेतना इत्यादयः अनेकशो विषयाः, अध्यात्मज्ञानस्य अनेकशो विषयाः उपनिषत्सु वर्तन्ते। अन्यच्च वेदानां सारभागः सरलया रीत्या रुचिरां शैलीम् अधिसृत्य उपनिषत्सु प्रतिपाद्यते। अविद्यान्धतमसविनाशात् सर्वत्र समादृताश्च सन्ति। उपनिषदां महत्त्वम् अक्षुण्णमेव वर्तते। अन्यच्च सर्वे मां ध्यानेन श्रुतवन्तः, अतः सर्वेभ्यः पुनः पुनः धन्यवादः, भूरिशो धन्यवादः। ओम सम्।